परिचराय अरण्यानां पतये नमः नमो वञ्चिते परिवञ्चते असितोणां पतये नमो नमो निसङ्गिणाय इरुत्तिवतो तस्कराणां पतये नमो नमः शिजिकाभ्याय जिघाश्च वंशदभ्यो मुष्णत्यतां पतये नमो नमो सिमदभ्यो नक्तमतः शरदभ्यो विकृतानां पतये नमः उष्णेष्णे गिरिचराय कुलुञ्चानां पतये नमः इष्मोदरभ्यो धन्वाय इभ्यश्च वो नमः अन्तान्वदोनेभ्यः प्रतिप्रधानोभ्यश्च वो नमः आयश्च तदभ्यो यश्च दभ्यः स्व वो नमः ऋषिभ्यो विधिभ्यश्च भस्य यो नमः सत्पदभ्यश्च जाग्रदभ्यश्च वो नमः शयानेभ्यः आसीनेभ्यः सभ्यश्च वो नमः सभाभ्यः स्थितिभ्यश्च भोतभ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो सभ्यो पतिभ्यश्च वो नमः व्याधिनीभ्यो विधिभ्यश्च यन्ति गभ्यश्च वो नमः ऊर्णाय हतिभ्यः स्वस्य वो नमो गणेभ्यो गणपतिभ्यश्च नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो वित्तेभ्यो वित्तपतिभ्यश्च वो नमो विश्वरूपेभ्यो विश्वभ्यश्च रूपेभ्यश्च वो नमः सेनाभ्यः सेनापतिभ्यश्च वो नमो रथेभ्यश्च वो नमः तन्त्रिभ्यश्च सङ्ग्रहीतेभ्यश्च वो नमो महदभ्यश्च अर्कैभ्यश्च वो नमस्तच्छब्दिभ्यो रथकारेभ्यश्च वो नमो कुलालेभ्यः करमारेभ्यश्च वो नमो निषादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः